सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। प्राचीनकाले काशीनगरे कश्चन धर्मात्मा महाराजः आसीत्। सः अत्यन्तं प्रजावत्सलः, न्यायेन राज्यं पालयति स्म। कदाचित् महाराजः मृगयार्थम् अरण्यं गतवान् आसीत्। ततः प्रत्यागमनसमये सः आकाशात् अवतरन्तं कञ्चित् देवदूतं दृष्टवान्। सः देवदूतः महाराजस्य समीपम् एव आगत्य उक्तवान्, महाराज, भवतः कृते स्वर्गलोके स्वर्णप्रासादः सज्जीकृतः अस्ति। भवान् तत्र सुखेन वासं कर्तुम् अर्हति इति। झटिति सः अन्तर्हितः अभवत्। महाराजः अत्यन्तं विस्मितः, सन्तुष्टश्च अभवत्। पुनः कदाचित् महाराजः वार्तां श्रुतवान् यत् कश्चन तपस्वी काशीम् आगतवान् अस्ति, उपवने निवसति च इति। महाराजः तस्य दर्शनार्थम् उपवनं गतवान्। तपस्वी ध्यानमग्नः आसीत्। महाराजः स्वेन नीतानि भक्ष्यभोज्यादीनि तस्य पुरतः स्थापयित्वा उपविष्टवान्। बहुकालः अतीतः। तपस्वी नेत्रे न उद्घाटितवान्। सः न ज्ञातवानपि यत् पुरतः महाराजः उपविष्टः अस्ति। परं महाराजः चिन्तितवान् यत् एषः तपस्वी मम अवमाननं कृतवान् इति। क्रुद्धः सः पार्श्वे पतितम् अश्वस्य पुरीशं तपस्विनः शिरसि क्षिप्त्वा राजभवनम् आगतवान्। कानिचन दिनानि अतीतानि। एकदा रात्रौ सः एव देवदूतः पुनरपि महाराजस्य समीपम् आगत्य उक्तवान्, महाराज, स्वर्गलोके भवतः स्वर्णप्रासादः अश्वपूरिशैः पूर्णः अस्ति। तत्र किञ्चिदपि स्थलं रिक्तं नास्ति इति। महाराजः तदा ज्ञातवान् यत् तस्मिन् दिने अहं तपस्विनः शिरसि अश्वपुरीशं क्षिप्तवान्, यत् तस्य एव परिणामः एषः इति। अनन्तरं सः मन्त्रिणः पुरोहितान् च आहूय मन्त्रालोचनं कृतवान्। पुरोहितः उक्तवान्, महाराज, बहवः जनाः भवन्तं विनाकारणं यथा निन्देयुः तथा करणीयं। तेन एषा समस्या परिहृता भविष्यति इति। महाराजः अङ्गीकृतवान्। गुप्तचराणां द्वारा स्वस्य विषये एव अपप्रचारं कारितवान्। सर्वेपि प्रजाजनाः महाराजस्य निन्दनं कृतवन्तः। परन्तु एकः लोहकारः महाराजस्य निन्दनं न कृतवान्। किञ्चित् दिनानन्तरं सः देवदूतः पुनः आगत्य महाराजम् उक्तवान्, महाराज, स्वर्गलोके भवतः स्वर्णप्रासादः इदानीं स्वच्छः जातः अस्ति, यतः भवतः निन्दकाः सर्वमपि अश्वपुरीशं भक्षितवन्तः। परं प्रासादस्य एकस्मिन् कोणे किञ्चिदिव पुरीशं शिष्टम् अस्ति, यतः कश्चन लोहकारः भवतः निन्दां न कृतवान् इति। तत्पश्चात् महाराजः वेषपरिवर्तनं कृत्वा तस्य लोहकारस्य समीपं गतवान्। नानाप्रकारैः तस्य द्वारा महाराजस्य निन्दनं कारयितुं प्रयत्नं कृतवान्। परन्तु लोहकारः नम्रतापूर्वकम् उक्तवान्, भोः महाशय, अहं महाराजस्य निन्दां न करिष्यामि, कस्यापि निन्दनं न करिष्यामि, यतः परनिन्दकः सः यस्य निन्दां करोति तस्य पापानि भुङ्क्ते। अहं कस्यापि पापं भोक्तुं न इच्छामि इति। महाराजः तस्य विचारं श्रुत्वा विस्मितः अभवत्। सः ततः निराशया प्रत्यागतवान्। परन्तु अनन्तरं सः बहु जागरूकतया राज्यं कृतवान्। मरणानन्तरं च स्वर्गं प्राप्तवान्।